श्री राम जय जय राम, श्री राम जय जय राख। नारायण समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। श्री गुरु शरण सरोज रज निज मन मुकुर सुधार, वर्णो रघुबर विमल जसु जो दायक फलचार। ओम श्री सीतारामचंद्राभ्याम नमः, उमा महेश्वराभ्याम नमः, श्री एकादश स्वधाम सरकार श्री हनुते नमः। ओम श्रीमद्भगवद्गीता अथ नमो नवमो अध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे, ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं, प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। असद्दधानाः पुरुषा धर्मस्यास्य परन्तप, अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। मया तत्मिदं सर्वं जगदव्यक्तमूर्तिना, मत्स्थानि सर्वभूतानि न चाहं ते स्वस्थितः। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं, भूतभून्न च भूतस्थो ममात्मा भूतभावनः। यथाकाश स्थितो नित्यं वायु सर्वत्र गो महान्, तथा सर्वाणि भूतानि मत्स्थानीत्युपधारये। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकीं, कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः, भूतग्राममिमं कृष्णमौसं प्रकृतेर्वशात्। न च मां तानि कर्माणि निमग्नन्ति धनञ्जय, उदासीनवसादीनमसक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरं, हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं, परं भावमजानन्तो मम भूतमहेश्वरम्। मोघासा मोघकर्मासु कर्माणो मोघज्ञाना विचेतसः, राक्षसी मासुरीं च वे प्रकृतिं मोहिनीं मृषताः। महात्मानस्तु मां पार्थो दैवीं प्रकृतिमाश्रिताः, भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः, नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते, एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञः स्वाधाहमहमौषधं, मन्त्रो अहममेवाज्यमहमग्निं हुतम्। पितामहस्य जगतो माता धाता पितामहः, वेद्यं पवित्रमोङ्कारो ऋक्सामो यजुरेव च। गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहेत्, प्रभुः प्रलयास्थानं निधानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्यामुत्सृजामि च, अमृतं च मृत्युश्च सत्सत्याहमर्जुन। त्रयविद्या मां सोमपाः पूतपापा, यज्ञैरिष्टा स्वर्गन्ति प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकामश्नन्ति दिव्यान् दिवि देव भोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं, क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं तयि धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते। अनन्याश्चिन्तयन्तो मां ये जनाः परिपासते, तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। वे ये अप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः, तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च, न तु मामभिजानन्ति तत्त्वेन तच्च्यवन्ति ते। यान्ति देवव्रता देवान् पितृयान्ति पितृव्रताः, भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम्।
पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तुपहस्नस्मश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यद्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा वियुक्तो मामुपैष्यसि। समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न मे न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम्। अपि चेत् सुदुराचारो भजते माम् अनन्यभाक् साधुरेव स मन्तव्या सम्यग् व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा सत्त्वं शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति। मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम्। किं पुनः ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमस्कं लोकमिमं प्राप्य भजस्व माम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यस्य युक्तमात्मानं मत्परायणः। ओम तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम 9मो अध्यायः। श्रीराम जय जय।